श्री दत्तस्तवम् भूतप्रेतपिशाचादय यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेय नमामि तम्। यन्नामस्मरणाददैन्यं पापतापच्च नश्यति भीतिग्रहातिदुःस्वप्नं दत्तात्रेयं नमामि तम्। दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति यन्निशिपि रोगाच्च दत्तात्रेयं नमामि तम्। संगजादेशकालोत्ता अपि साङ्क्रमिका गदा श्यामन्ते यस्मरणतो दत्तात्रेय नमामि तम्। सर्ववृश्चिककृष्ठदुष्टानां विषार्तानां शरीराणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तम्। त्रिविधोत्पादशमनं विविधारिष्टनाशनं यन्नाम कुरभिदिग्नं दत्तात्रेयं नमामि तम्। वैर्यादिकृतमन्त्रादि प्रयोगास्य कीर्तिना नश्यन्ते देवबन्धश्च दत्तात्रेय नमामि तम्। यच्च स्मरणादस्य गतनष्टादिलभ्यते यः ईशं सर्वत्र तस्थानां दत्तात्रेय नमामि तम्। जयलाभच्च यशः कामधार्तो दत्तस्य यस्तवं भोगमोक्षप्रदस्येमं परेधं दत्तप्रियो भवेत्। श्रीगुरुदेव दत्त। अत्र पुत्र महातेजो दत्तात्रेय महामुनि सत्यस्मरणमात्रेण सर्वपापैः प्रमुच्यते। गुरुदेव दत्तात्रेय स्वामिने नमो नमः।